प्रणतक्लेशनाशाय गोविंदाय नमो नमः। जन्माद्यस्य तोन्मयादितरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमृदां यथा विनिमयो यत्तस्य सर्को मृषा धाम्ना स्वेन तदा निरस्तकुहकं सत्यं परं धीमहि धर्मप्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तुशिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषवित्तच्छनात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसम् आलयं मुहुरहो रसिकाः भुवि भावुकाः हरये नमः। इति संवृतसंभारः पुरुष अवयवैरहं तमेव पुरुषं यज्ञं तेनैव अयजम् ईश्वरम् इति वदति। इति संवृतसंभारः इति शब्दः इति शब्दः आदिः इत्यर्थः। संवृतसंभारः एवमादि संपादित यज्ञोऽहम् यज्ञसाधनोऽहम् एवञ्च यानि यज्ञसाधनानि आवश्यकानि यज्ञार्थं तानि साधनानि अहं सम्पादितवान्। एवं संवृतसंभारः संवृतसंभारः इत्यस्य अर्थः कः? यज्ञं एवं क्रमेण मया यदावश्यकमासीत् यज्ञसाधनानि तानि साधनानि अहं सम्पादितवान्। एवमादि सम्पादित यज्ञसाधनः अहं पुरुष अवयवैः एव पुरुष अवयवत्वेन कल्पितैः पश्वादिभिः तमेव यज्ञपुरुषं मयि पूर्वम् अनुविष्टः हरिः तेनैव अहं प्रेरितश्च। एवञ्च यः मामनुविष्टः अनुप्रविष्टः यः मां प्रेरितवान् तादृश स एव यज्ञपुरुषः। देशकालपश्वादि साधनेषु च आहितः कः? स एव। एवञ्च मद्दृष्टिविषयः इदानीं कः? स एव। तादृश साक्षात् हरिरेव इदानीं यज्ञपुरुषः। तादृश यज्ञपुरुषम् अयजम् अहं यज्ञं कृतवान् इति अहम् अयजम् इति उच्यते अत्र। इति संवृतसंभारः पुरुष अवयवैः अहं तमेव पुरुषं यज्ञं तेनैव अहम् अयजम् ईश्वरम् इति वर्तते। तदेव उक्तम् अत्र। अर्थात् हरेः प्रतिमारूप शरीर अवयवाः यज्ञसाधनानि यानि उपलब्धानि मया इदानीं तानि साधनानि पुनः भगवतः हरेः प्रतिमारूप शरीर अवयवाः एतादृश यज्ञसाधनानि उपयुज्य अहं पूजासामग्रीन् उपयुज्य अहं तमेव यज्ञपुरुषम् अहम् आराधितवान् इति इदानीं सः वदति। इति संवृतसंभारः पुरुष अवयवैरहं तमेव पुरुषं यज्ञं तेनैव अहम् अयजम् ईश्वरम् इति उक्तम्। अत्र तात्पर्यम् एवं लिखितमस्ति। त्रिलोकस्थानगं विष्णुम् अयजच्च समाहितः तद्रूपभूतान् त्रीन् लोकान् पशून् कृत्वा महामनाः
इति गारुडपुराणे उक्तम्। अतः अत्र एवमुच्यते, गारुडपुराणे एवं लिखितं, त्रिलोकस्थानगं विष्णुम् अयजच्च समाहितः, तद्रूपभूतान् त्रीन् लोकान् पशून् कृत्वा महामनाः। अत्र त्रयः लोकाः सन्ति, भूः भुवः स्वहः इति। एतेषु त्रिलोकेष्वपि वर्तते भगवान् विष्णुः। एवञ्च तं विष्णुं ब्रह्मा वदति, तं विष्णुम् अहम् आराधितवान्, अहम् अयजम् इति उक्तवान्। अत्र त्रिलोकस्थ विष्णुं यज्ञसाधनानि कानि इति चेत् एतदुच्यते पुनः। त्रयः लोकाः, ये त्रयः लोकाः सन्ति, तान् त्रीनपि लोकान् पशुत्वेन सः मनसि आलोच्य, पशुत्वेन चिन्तयित्वा, मानसयज्ञेन साक्षात् चतुर्मुख ब्रह्मा आराधनं कृतवान् इति गरुडपुराणे उक्तम्। त्रिलोकस्थानगं विष्णुम् अयजच्च समाहितः, तद्रूपभूतान् त्रीन् लोकान् पशून् कृत्वा महामनाः। यज्ञार्थं पशुः आवश्यकः। अत्र त्रयः लोकाः वर्तन्ते, तान् त्रीन् लोकान् पशुत्वेन सतु मनसि विचिन्त्य मानसयज्ञेन अयं ब्रह्मा भगवन्तं विष्णुम् आराधितवान्। विष्णुः कुत्र वर्तते? त्रिलोकगं विष्णुं। लोकत्रयेपि साक्षात् विष्णुनासीत्, तमेव विष्णुं, तद् प्रतिमाभूताः ये लोकाः आसन्, तान् लोकान् पशुत्वेन सः समालोच्य आराधनं कृतवान्, मानसयज्ञं समाचरितवान् इति गरुडपुराणे उच्यते। यतः कर्मस्वरूपं किं, देवतास्वरूपं किम्, अपि च परमात्मनः स्वरूपं किम् इत्यादिकं विज्ञाय यज्ञम् आचरणीयं भवति। अतः तत्र साधनानि त्रीणि सूत्राणि इति अत्र उक्तं। सूत्राणि कानि इति चेत् कर्ममीमांसासूत्रं, देवमीमांसासूत्रं, ब्रह्ममीमांसासूत्रम् इति सूत्रत्रयं वर्तते। तादृशसूत्रत्रयम् अत्र साधनम्। अतः तदपि स्वीकृत्य सः एवम् अयजम् इति ब्रह्मा वदति। ततस्ते भ्रातर इमे प्रजानां पतयो नव, अयजन् व्यक्तमव्यक्तं पुरुषं सुसमाहिताः, तेन देवा अयजन्त साध्या ऋषायश्चगे इति पुरुषसूक्ते वर्तते। इदानीं सर्वं पुरुषसूक्तस्यैव इदानीं व्याख्यानम् अत्र प्रचलदस्ति। एवञ्च पुरुषसूक्ते किं वर्तते? तेन देवा अयजन्त साध्या ऋषायश्चगे पशून्तान् चक्रे वायव्यान् आरण्यान् ग्राम्यांश्चगे इत्यादिकं वर्तते। इदानीं तस्यैव व्याख्यानम् अत्र कृतमस्ति। काले ततस्ते भ्रातर इमे प्रजानां पतयोरम अयजन् व्यक्तमव्यक्तं पुरुषं सुसमाहिताः इति उक्तम्। अत्र स्वकृतयज्ञस्य व्याप्तिम् इदानीं सः कथयति। स्वस्य सर्वस्मात् शैष्ट्यं, स्वकर्मणः प्रामाण्यं च इदानीं दर्शितं भवति अनेन। तत्र ब्रह्मणः सकाशात् मरीच्यादयः समुत्पन्नाः इति पूर्वमेव अस्माभिरुक्तम्। इदानीं ब्रह्मा किं करोति? नारदं प्रति एतत् सर्वं वदति।
अतः नारदम् उद्दिश्य सः वदति ते तव भ्रातरः ते इत्यस्य तव इत्यर्थः तव भ्रातरः के मरीच्यादयः न सनकादयः अत्र इति न सनकादयः यतः ब्रह्मणः सकाशात् ब्रह्मणः विविध अङ्गेभ्यः 10 जनाः समुत्पन्नाः मरीचिः अत्रि कश्यपः मरीचि अत्रि कश्यप आङ्गिराः पुलस्त्य पुलः क्रतुः भृगुः दक्षः नारदः एवं क्रमेण 10 जनाः समुत्पन्नाः अतः नारदं प्रति इदानीं वदति तव भ्रातरः अर्थात् मरीच्यादयः प्रजानां पतयः इमे ते प्रजानां पतयः सनकादिव्यावृत्तत्वम् एतदुच्यते प्रजानां पतयः इति उक्तम् यतः सनकादयः अपि ब्रह्मणः पुत्राः एव परन्तु ते सन्न्यासाश्रमं स्वीकृत्य साधनानुष्ठानार्थं गताः अतः अत्र उच्यते ते भ्रातरः इमे प्रजानां पतयो नव इति अतः नारदं विहाय 9 अवशिष्टाः ते प्रजानां पतयः यतः तेभ्यः पुनः प्रजाः समुत्पन्नाः अतः व्यक्तं भक्तानुकंपया प्रत्यक्षीभूतम् अव्यक्तं स्वभावतः समाहिताः चित्तैकाग्र्या उपेताः यथा वस्तु तथा ज्ञानिनो वा इत्यर्थः अर्थात् अत्र किमुच्यते तेन देवा अयजन्त इति पुरुषसूक्ते यदुक्तं तद्रीत्या तव सोदराः मरीच्यादयः मुनयः अपि तथैव अयजन् अहम् अयजं ते अयजन्त यज्ञपुरुषमेव ते आराधितवन्तः तदानीं यद्यपि स्वभावतः अव्यक्तः भगवान् हरिः सः यज्ञपुरुषः एतेषां यज्ञेन सुप्रसन्नः सन् सः प्रकटी बभूव इति उच्यते अत्र ततस्ते भ्रातरः इमे प्रजानां पतयो नव अयजन् अनन्तरम् अव्यक्तं व्यक्तं पुरुषं सुसमाहिताः स्वभावतः अव्यक्तः साक्षात् विष्णुः तत्त चित्रैकाग्र्या उपेताः एते नवमुनयः अयजन् अतः तदानीं सः पुरुषः व्यक्ततां गतवान् इति अत्र उच्यते ततस्ते भ्रातर इमे प्रजानां पतयो नव अयजन् व्यक्तमव्यक्तं पुरुषं सुसमाहिताः ततश्च मनवः काल ईजिरे ऋषयो अपरे पितरो विबुधा दैत्याः मनुष्या कृतिभिर्विभुम् अत्र काले इति उक्तं काल इत्यस्य वसन्त आदिकालः ततश्च मनवः वर्तन्ते स्वयंभुवः स्वायंभुव स्वारोच्य उत्तम तापता रैवत वैवस्वत सावर्णी दक्ष सावर्णी ब्रह्म सावर्णी देव सावर्णी इत्यादि चतुर्दश मनवः सन्ति ते मनवः काले अनन्तरं वसन्तादिरूपे काले अथवा स्वस्वकाले ऋषयः अपरे ऋषयः इत्यस्य पूर्वं मरीच्यादीनाम् उल्लेखः कृतः अतः मरीचि व्यतिरिक्ताः अन्ये ऋषयः अनन्तरं पितरः अर्यमादयः पितरः विबुधाः इति वर्तते अर्थात् इन्द्रादयः देवाः दैत्याः प्रह्लादादयः दैत्याः मनुष्याः प्रियव्रतप्रभृतयः मनुष्याः क्रतुभिः यज्ञैः विभुं पुरुषं साक्षात् सर्वत्र व्याप्तं भगवन्तं श्रीहरिं
अयजन्त इति अत्र अन्वयः। अतः एतदुच्यते अत्रापि पुनः यज्ञेन यज्ञपुरुषं हरिं के अयजन्त इति चेत् एतत् सर्वं क्रमेण उच्यते। प्रथमतः साक्षात् ब्रह्मा तदवयवभूतैः एव यज्ञसाधनानि उपयुज्य स एव प्रथमं यज्ञपुरुषं भगवन्तं हरिं सः अयजत्। अनन्तरं मुनः मरीच्यादयः ब्रह्मा मानसपुत्राः यागं कृतवन्तः, यज्ञपुरुषम् आराधितवन्तः। पुनः इदानीमुच्यते ततश्च मनवः काले ईजिरे ऋषयः अपरे पितरः विबुधाः दैत्याः मनुष्याः क्रतुभिः विभुम् ईजिरे इति अत्र उक्तम्। अतः पुनः अत्र अपरे इत्यस्य इति उक्तं मरीच्यादि अतिरिक्ताः पितरः पितृदेवाः के अग्निश्वात्ताः इत्यादयः पितृदेवताः, विबुधाः इन्द्रादयः, दैत्याः प्रह्लादादयः, मनुष्याः प्रियव्रतप्रभृतयः क्रतुभिः यागैः अत्र अहं भवान् इत्यारभ्य ततश्च मनवः इत्यन्तैः ग्रन्थैः पुरुषसूक्तार्थः अत्र सम्यक् विवृतो वर्तते। एवञ्च पुरुषसूक्ते यदुक्तं स एव विषयः अत्र श्लोकेषु पुनः अत्र विवृतो वर्तते। तदुक्तं सर्वं पुरुषः इत्यनेन पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः इत्यादिकम् उक्तं। पुरुष एव इदं सर्वम् इत्यस्य व्याख्यानं तदानीं पूर्वमेव भागवते तस्य व्याख्यानं कृतम्। अर्थात् सर्वमपि भगवदधीनं वर्तते, अतः पुरुष एव इदं सर्वम्। इदं सर्वं पुरुष एव विष्णुमुद्दिश्य वदति, इदं सर्वं पुरुष एव। चराचरात्मकम् इदं जगत् पुरुष एव। अर्थात् पुरुषस्य चराचरात्मक प्रपञ्चस्य च नैव अत्र अभेदः उच्यते। यतः भगवतः चैतन्यरूपत्वं वर्तते, तस्य किं जडेन किम् ऐक्यम् उच्यते वा? अद्वैतमतेपि जडेन ऐक्यं नोच्यते। अतः इदं सर्वं पुरुष एव इत्यस्य चराचरात्मकम् इदं सर्वं पुरुष एव, पुरुष अधीनमेव इत्यर्थः। न पुनः पुरुषेण साकम् अत्र अभेदः उच्यते इति न मन्तव्यम्। यस्मात् अयं न्यायो वर्तते, यदधीनं यतः सर्वं तत्तदित्येव भण्यते इति वर्तते। यदधीनं यतः सर्वं भगवदधीनं वर्तते एतत् सर्वं जगत्, चराचरात्मकं जगत्, अतः तदित्येव भण्यते। अतः पुरुष एव इदं सर्वम् इत्युच्यते। अतः अत्र अभेदः न, सर्वस्यापि पदार्थस्य भगवदधीनत्वम् उच्यते। अत एव पुरुष एव इदं सर्वम् इति व्याख्यानम् आरब्धं। ततः पुरुषसूक्तस्यैव एतावत्पर्यन्तं व्याख्यानं कृतम् इति उच्यते। अतः क्रतुभिः यागैः अत्रहं तत्र एतत् सर्वं तेन इदम् इत्यनेन सहस्रशीर्षः पुरुषः इत्यस्य सर्वस्यापि व्याख्यानं तदारभ्य एतत् सर्वं कृतम्। अनन्तरम् उत्तरत्र पुनः उच्यते, ततश्च मनवः काल ईजिरे ऋषयो अपरे पितरो विबुधा दैत्याः मनुष्याः क्रतुभिः विभुम् नारायणे भगवती तदिदं विश्वमाहितं गृहीतमायोर्गुणे सर्गादौ अगुणे स्वतः एतदपि उच्यते। नारायणे भगवती तदिदं विश्वम् आहितं गृहीतमाय उरुगुणे सर्गादौ
अगुणे स्वतः इति उक्तम्। तद्द्रव्यम् अत्यगात् ಅಲ್ಲಿ पुरुषसूक्ते अत्यगात् इत्यादिकम् उक्तं तत्र तदेव इदानीं पुनः उच्यते। भक्त्यादिभिः अत्र उत्तमत्वम् उच्यते न तु स्वरूपतः इत्युक्तमेव अर्थं पुनः इदानीम् अत्र स्फुटयन् तस्य उपसंहारं पूर्वं यदुक्तं तस्य उपसंहारः इदानीं क्रियते। नारायण इति नारायणे भगवति तदिदं विश्वमाहितं। पुण्डरीक कटाक्ष प्रेक्षण प्राप्त सर्वप्रभावः अहं ब्रह्मा इदानीं वदति। पुण्डरीकाक्षस्य कटाक्षः मधुपरी पातितः अतः तत्प्रभावेण अहं प्रभाव तत्प्रभावेणैव अहम् एतत् सर्वम् अहम् अकरवम्। अतः तादृश पुण्डरीक कटाक्ष प्रेक्षण प्राप्त सर्वप्रभावः अहं। यदा तस्य कटाक्षः अस्माकम् उपरि पतति तदानीं सर्वोऽपि प्रभावः अस्माकं प्रति आगच्छति। अतः तादृश सर्वप्रभावः अहं तमेव नारायणं यज्ञादिभिः अयजम्। यदि तादृशप्रभावः यदि न भवति तर्हि कथं वा तं यष्टुं शक्यते। अतः अहमयजं कथं तत्प्रभावेन मयि सतु प्रभावः भगवत्कटाक्षेणैव सम्प्राप्तः इति उक्त्वा तत्र तदेव उच्यते पुनः अहमयजं यस्मात् तस्मात् इदमस्मात् अस्मदादि यद्विश्वम् इदानीं वर्तते एतत् सर्वं विश्वं तस्मिन् नारायणे एव आहितम्। अर्थात् एतत् चराचरात्मकं जगत् नारायणे आहितम् इति उच्यते। विश्वमाहितं नारायणे भगवति तदिदं विश्वमाहितम् इति उक्तं। तदिदं सर्वम् अपि विश्वं नारायणे भगवति नारायणे आहितम् इति उक्तम्। आहितं नाम किं? तदाधारतया तदधीनतया तद्व्याप्ततया इदं सर्वं विश्वं नारायणे अवस्थितम् इत्यर्थः। अर्थात् एतत् सर्वमपि जगत् भगवति वर्तते इत्यस्य अर्थः कः? भगवदधीनत्वेन वर्तते इत्येकः अर्थः। अनन्तरं भगवान् अत्र जगति सर्वत्रापि व्याप्तो वर्तते इत्यर्थः। अपि च भगवान् एव अस्य समग्रस्य प्रपञ्चस्य आधारभूतः इत्यर्थः। एतदेव अत्र उच्यते। किमुच्यते? तदिदं सर्वं विश्वं नारायणे भगवति आहितम् इति अत्र लिखितम्। गृहीत मायोरुगुणे सर्गादौ अगुणे स्वतः इति उच्यते। एतत् सर्वम् आहितं वर्तते अवस्थितम् इति उक्तं। तस्य कारणं किम् इति चेत् गृहीतमाया उरुगुणे इति उच्यते। सत्त्वादिगुणाधीनम् एतत् सर्वम् अर्थात् प्रकृतिमध्ये सत्त्वगुणः रजोगुणः तमोगुणः इति गुणत्रयं कुत्र वर्तते? एतस्मिन् जगति वर्तते। अतः सत्त्वादिगुणाधीनम् एतत् सर्वं भवति। ते च सत्त्वगुण रजोगुण तमोगुणाः ते च अनेन गृहीताः। अतः सर्वमपि जगत् तस्मिन् आहितम्। ग्रह उपादाने इति धातुः। अतः यदा भगवान् सत्त्वगुण रजोगुण तमोगुणान् गृहीतवान् स्वाधीनत्वेन तदानीं यत्र एते गुणाः वर्तन्ते
तज्जगदपि भगवति समागतम् इत्यर्थः। अतः सर्गादौ उपादेनीकृत प्रकृत्या प्रकृत्युरुगुणे अस्य अन्यदा पुनः पुनः यदा सृष्टिकाले पुनः सृष्टिकालस्य आरम्भः यदा भवति तदानीं प्रकृतिम् उपादानत्वेन सह स्वीकरोति। एवञ्च उपादानीकृत प्रकृति उरुगुणे अन्यदा समीपावास समीप अवाप्त उरुगुण इत्यर्थः। हरेः जीवजडवत् गुणसम्बन्धः वर्तते वा? प्रकृत्या एतत् सर्वं पञ्चभूतादिकं निर्मितं वर्तते। प्रकृतिमध्ये गुणत्रयसम्बन्धो वर्तते। एवञ्च पञ्चभूतेष्वपि गुणत्रयं वर्तते एव। पञ्चभूतवीरेव इदं शरीरमपि समुत्पन्नम्। अतः अस्माकं शरीरेपि गुणत्रयसम्बन्धः वर्तते एव। भगवता एते गुणाः स्वीकृताः स्वाधीनत्वेन, परन्तु भगवतः एतेषां गुणानां यथा अस्माकं सम्बन्धो वर्तते तथा गुणानां सम्बन्धः किं भगवतोऽपि वर्तते वा इति चेत् जीवजडवत् जीवस्यापि गुणसम्बन्धो वर्तते, जडस्यापि गुणसम्बन्धो वर्तते। तद्वदेव किं गुणसम्बन्धः भगवतोऽपि वर्तते, यतः सोऽपि गुणान् स्वीकृतवान् इति उक्तं किल इति चेत् अतएव उच्यते गृहीत माया उरुगुणे सर्गादौ अगुणे स्वतः इति उक्तम्। अगुणः इत्यर्थः। सः अगुणः जीवस्य स्वतः गुणराहित्येपि मिथ्या अभिमानवशात् जडस्य तु तन्मयत्वात् गुणत्वं युज्यते। हरेः जडत्वमपि नास्ति, अपि च मिथ्याभिमानोऽपि नास्ति। जीवस्य मिथ्याभिमानो वर्तते इति दृष्ट्या देहं स्वीकृत्य देहभेदज्ञानं जीवे नास्ति इति दृष्ट्या मिथ्या अभिमानात् जीवस्यापि गुणसम्बन्धः भवति। जडस्य तु जडः तु प्रकृते परिणामः अयं जडः, अतः तत्र साक्षात् गुणसम्बन्धः वर्तते एव। भगवतः गुणसम्बन्धो नास्ति। कुतः इति चेत् भगवान् हरिः नैव जडः, चैतन्यस्वरूपं भगवद्रूपम्। अतः जडात्मकत्वं नास्ति, अतः साक्षात् गुणसम्बन्धो नास्ति। इन जीवे यथा मिथ्याभिमानात् गुणसम्बन्धो वर्तते तथा भगवती देहं स्वीकृत्य मिथ्याभिमानो नास्ति। यतः अस्माकं योऽयं जडात्मकः देहः इदं शरीरं वर्तते, तच्च शरीरं जीवात् भिन्नम्। परन्तु अत्र मिथ्याभिमानः अस्माकं। भगवतः तथा विभिन्न देह एव नास्ति। भगवतः देहः वर्तते, सोऽपि देहः चैतन्यरूपमेव। अतः अस्माकं जीवाभिन्नं यत् शरीरम् अस्माकं वर्तते तद्वत् भगवतः विभिन्न शरीरमेव नास्ति। अतः तत्र मिथ्याभिमानोऽपि नास्ति। अतः मिथ्याभिमानादपि ईश्वरस्य गुणसम्बन्धः कदापि न भवति। जडे तु साक्षात् गुणानां परिणामः एव भवति, परन्तु
जडत्वं नास्ति अतः गुणसम्बन्धो नास्ति, मिथ्याभिमानो नास्ति अतः गुणसम्बन्धः ईश्वरस्य हरेः न भवति इति उच्यते। तदेव उक्तं सर्गादौ अगुणे स्वतः अगुणे तस्मिन् तद् अतएव उक्तं सः गुणत्रयरहितः वर्तते। गुणत्व अतन्वयात् बहिः समीप एव सदा अवस्थानात् गृहीतगुणत्वं युक्तम्। एवञ्च गृहीतमाया उरुगुणे इति उक्तते किल। माया नाम प्रकृतिः। प्रकृतिमध्ये उरुगुणः सत्त्वगुण रजोगुण तमोगुणाः प्रकृतिमध्ये वर्तन्ते। तादृशगुणान् भगवान् स्वीकृतवान् इति उक्तं किल इति चेत् एवञ्च गुणसम्बन्धः भवति वा इति चेत् नैव, समीपे एव सन्ति। भगवदधीनतया गुणत्रयाः सन्ति, पुनः न पुनः भगवत्स्वरूपदाङ्गताः अथवा भगवतः गुणसम्बन्धो नैव। तान् गुणान् भगवान् स्वीकृतवान्, तदेव उच्यते गृहीत इति। अतः ग्रहणम् इति शब्दप्रयुक्तः। उपादानं ग्रह उपादाने इति धातुः। एवञ्च उपादानं कृतवान् तावदेव तत्सम्बन्धः भगवतः कदापि न भवति, समीप अवस्थानमेव वर्तते इति उक्तम्। उरु इत्यनेन हरेः अतिशयितमाहात्म्यं सूचितम्। तदेव उच्यते गृहीतमाया उरुगुणे इति उक्तं। भगवतः नित्यं गृहीता सत्त्वाद्याः जीववज्जडवन्नतु मिथ्यामानात् स्वरूपत्वात् स्वातन्त्र्ये बहिरेवतु इत्येतदत्र प्रमाणं वर्तते। पुराणेषु एतदुक्तम्। अतः नारायणे भगवति तदिदं विश्वमाहितं गृहीतमायोरुगुणे सर्गादौ अगुणे स्वतः। अतः भगवती गुणानां सम्बन्धो नास्ति, परन्तु सृष्टिकाले सः गुणत्रयं स्वीकृत्य प्रकृतिम् उपयुज्य सः सृष्टिकार्यं करोति। एवञ्च सृष्टिकाले प्रकृतिगतगुणान् सृष्ट्यर्थं सः उपयोगं करोति तावदेव, न पुनः त्रिगुणानां प्रभावः एतस्मिन् भगवति त्रिगुणानां प्रभावः कदापि न भवति, तत्प्रभावमध्ये नैव पतति। वयं तु जीवाः सर्वदा त्रिगुणबद्धाः, वयं यथा तथा भगवान् कदापि त्रिगुणबद्धो न भवति। अतः स एवास्य प्रपञ्चस्य आधारभूतः इति वक्तुं शक्यते। अन्यथा प्रपञ्चस्य कथम् अयम् आधारभूतो भवति? यदि गुणत्रयसम्बन्धः एव भगवति वर्तते चेत् तस्य आधारभूतत्वं कथम् इति प्रश्नः जागर्ति। अतः तथा नास्ति। नारायणे भगवति तदिदं विश्वमाहितं गृहीतमायोरुगुणे सर्गादौ अगुणे स्वतः इति सुस्पष्टम् उक्तम्। हरये नमः। हरे नमः। हरे नमः। धन्यवादः। तते पद्मावती वर्तते अद्य। हरे कृष्ण। ओ हरये नमः। हम्म। दर्शनं सञ्जातं। सर्वे पुनः आगच्छन्तु कृपया इति प्रार्थया। धन्यवादः। हरे नमः। धन्यवादः। हरे